ओम शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ओम शांति शांति शांतिः। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदायकर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वो वप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्म विद्याचार्याय नचिकेतसे च। विंशतितममन्त्रतः उच्चारणं कुर्मः। अणोरणीयान् महतो महीयान् अणोरणीयान् महतो महीयान् आत्मास्य जन्तोर्निहितो गुहायाम् आत्मास्य जन्तोर्निहितो गुहायाम् तमक्रतुः पश्यति वीतशोको तमक्रतुः पश्यति वीतशोको धातु प्रसादान्महिमानमात्मनः आसीनो दूरं व्रजति शयानो याति सर्वतः कस्तं मदामदं देवम् मदन्यो ज्ञातुमर्हति। धातु प्रसादात् आत्मनः महिमानं सह विजानाति इति पूर्वम् उक्तम्। धातु प्रसादात् अर्थात इंद्रियादि कार्यकरण संघातम यदस्ति एतस्य कृपा। एतस्य कृपा अर्थात यदि देहस्य बाह्य विषयेषु आसक्तिः भवति, इंद्रियाणां बाह्य विषयेषु आसक्तिः भवति, मनसः
बाह्य विषयेषु आसक्ति भवति, बुद्धिः बाह्य विषयेषु अपि यदि आसक्ता भवति तदा कार्यकरण संघातस्य आध्यात्मिक यात्रायां योगदानं न संभवति। यदि योगदानं न संभवति तर्हि कार्यकरण संघातस्य देहादीनां तत्र कृपा प्रसादः नास्ति। यदि देहः स्वस्थतया एतस्मिन् कार्ये अर्थात प्रत्यगात्म विषये प्रत्यगात्म चिंतन विषये यदि सुष्ठुतया अवतिष्ठति, मनः अपि तदनुसारमेव, तस्मात् इंद्रियाणि अपि इतस्ततः न गच्छन्ति, बुद्धिरपि तदनु सर्वेषां नियन्त्रणं कृत्वा अर्थात इंद्रियाद्यारभ्य मनः यावत् सर्वमपि विषयेभ्यः प्रति आहृत्य स्वीकृत्य एकम् आत्मचिन्तनमेव करोति, तत्र एव अभिरता भवति बुद्धिः। तस्मात् एव तस्य आत्मनः कृपा इति उच्यते। अंतःकरणस्य बुद्धेः देहादीनां कृपा इति उच्यते। सा कृपा एव धातु प्रसादः इति अस्माभिः विचारितम्। एवं चेत् धातु प्रसादात् यदा अंतःकरणं शुद्धं भवति तदा तस्मिन् शुद्धान्तःकरणे तत् ज्ञानं तिष्ठति। अस्माकं पुरतः यावदपि उत्तमम् उत्तमरीत्या च उत्तमः आचार्यः बोधयति, परन्तु यदि अस्माकं मनसि विक्षेपाः भवन्ति तदानीं न किमपि प्रविशति न च किमपि तिष्ठति। तस्य प्रत्यक्षम् एतदेव कारणमस्ति। यतः मनसि बुद्धौ अंतःकरणे भिन्न भिन्नाः विपरीत प्रत्ययाः भवन्ति, विपरीत विचाराः भवन्ति, उद्वेगः भवति। तस्मात् कारणात् बाह्य विचारः यः अस्ति तस्मात् कारणात् उत्तम विचाराणां प्रवेशः तत्र न संभवति। न केवलम् उत्तम विचाराणां प्रवेशः, तस्मिन् समये अन्यत् किमपि कश्चन वदति चेदपि तदपि न प्रविशति। कारणं मनसः अवस्था विक्षेपयुक्ता अस्ति। अतः मनसः शान्तिः मनसः शान्तिः अस्ति चेत् यदि अंतःकरणे अपि शुद्धता नास्ति तदानीमपि सः विषयः बुद्धिं तं विषयं बुद्धिः सम्यक्तया न गृह्णाति। यतः बुद्धि तर्क तत्र तर्क वितर्कं करोति। एतत् स्वीकृत्य किम्, एतेन किं प्रयोजनम्, एतत् किम्, एवम् एतेन जीवनं न भवति। तस्मात् यदि बुद्धिः शुद्धा अस्ति अर्थात रागद्वेष रहिता अस्ति, मल विमुक्ता अस्ति, बाह्य विषयेभ्यः दूरं तिष्ठति, एवं रागादि रहिता बुद्धि अस्ति, शुद्धा बुद्धि अस्ति चेत् योग्यायोग्यं विचारं कर्तुं सामर्थ्यम् अस्ति, समर्था भवति। अतः योग्यायोग्य विचार समर्था बुद्धिः एव संस्कार युक्ता बुद्धि इति उच्यते। एवं यदा सुसंस्कृता बुद्धि अस्ति तदा सा सुसंस्कृता बुद्धिः एव आत्मनः विषये विचारं कर्तुं शक्नोति। श्रोतुं मनः तिष्ठति, शृणोति चेत् श्रुत्वा ज्ञानं संभवति, ज्ञानं प्राप्नोति चेत् तस्मिन् विषये यदि संशयाः सन्ति निराकरणाय पुनः चिन्तनं करोति, मननं करोति। एवं कृत्वा सः आत्मनः
स्वरूपम अवगंतुम शक्नोति। एवमस्ति चेत् आत्मनः स्वरूपम अवगच्छति। अतः तस्य कृते एव आत्मा विज्ञेयः भवति। अर्थात आत्मा साक्षात्कार विषयः भवति। आत्म साक्षात्कारं कर्तुं सः समर्थः भवति। तस्मात् विपरीतं यदि कोऽपि अस्ति चेत् तस्य आत्मनः साक्षात्कारं कर्तुं समर्थः न भवति। ते एव प्राकृतपुरुषाः असंस्कृतपुरुषाः इति उच्यन्ते। तमेव अंशं दर्शयति। तं देवम् एतम् एतादृशं देवम् आत्मानं ब्रह्म परमात्मानं मदन्यः अर्थात प्राप्त धातु प्रसादः येन धातु प्रसादः प्राप्तः अस्ति तादृशः मां विहाय अन्यः कश्चन एतं देवम् अवगन्तुं न शक्नोति। किमर्थं न शक्नोति? यतः तस्य बुद्धौ तर्कदृष्ट्या अपि एतत् कथमपि सिद्धं न भवति। किमर्थं सिद्धं न भवति? कोऽपि एवं वदति आत्मा इदानीम् अत्र अस्ति, अनन्तरं कश्चन वदति अमेरिकायाम् अस्ति, अत्र अस्ति, इतः साक्षात् अमेरिकां प्राप्तवान् इदानीमेव। एवं वयं तु देहम् अधिकृत्य चिन्तनं कुर्मः। अहमत्र भारते हिमालये अस्मि, अहम् अमेरिकायाम् उपविश्य भवद्भिः सह इदानीं वार्तालापं कुर्वन् अस्मि। कथं सम्भवति? देहः एकस्मात् स्थानात् अपरं स्थानं प्रति कथं गन्तुं शक्नोति? आत्मा एकत्र अस्ति अन्यत्रापि अस्ति इति वदामः चेत्, सर्वत्र अस्ति इति वदामः चेत् आत्मनः स्वरूप विषये परफेक्ट ज्ञानम् आवश्यकमस्ति। समीचीनतया यदि आत्मा न अवगतः चेत् आत्मा सर्वत्र अस्ति इति वक्तुं न शक्यते। यतः अहं स्वात्मानं स्वीकृत्य अस्मि इति यदा अवधारयामि तदा मम स्वात्मनः स्वीकरण विषये मम बुद्धिः कीदृशी अस्ति? अमुकं नाम देहः, अमुक स्थाने अस्मि, अमुक कालः अस्ति, अमुक समये, अत्र दिनं तत्र रात्रिः, एवं सर्वं कथं सम्भवति? अतः यावत् कालपर्यन्तं यथा अहम् आत्मनः विषये अवगच्छामि तथा अन्यः कश्चन कथम् अवगच्छति? न अवगन्तुं शक्नोति। यथा अहम् अवगच्छामि तदा एव अवगन्तुं शक्नोति। यथा मया धातु प्रसादः प्राप्तः अस्ति, इन्द्रियाणां देहेन्द्रियाणां कृपा मया यथा प्राप्ता अस्ति तथैव अन्यः कश्चन प्राप्नोति चेत् एतद् विषये तस्य बुद्धिः अवगच्छति, तिष्ठति। कथमस्ति? अयम् आत्मा देहादिरीत्या पश्यामः चेत् अत्र देहानां स्थितिः पृथक्, आत्मनः स्थितिः पृथक्, द्वयोः मेलनं कथं सम्भवति? एकत्र जन्म नास्ति, अजः जन्म अस्ति चेत् मरणं, तत्र अमृतत्वम्। अतः इत्यादि रीत्या सर्वविध भेदाः सन्ति। एवं भेदयुक्तम् आत्मानं सः यदा पश्यति तदा सः आत्मानं कथंचिदपि अवगन्तुं न शक्नोति इत्यर्थः। अतः किम् उच्यते? मदन्यः कः ज्ञातुम् अर्हति? किमर्थम् एवम् उच्यते? आसीनः दूरं व्रजति। अयम् आत्मा आसीनः उपविष्टः अस्ति परन्तु वेगेन दूरं गच्छति। वेगेन दूरं गच्छति इत्युक्ते कथम्? अस्माकं तिस्रः अवस्थाः भवन्ति। जागृत अवस्था,
स्वप्नावस्था, सुषुप्त्यवस्था। जागृत अवस्थायाम् एकस्मिन् स्थाने स्थित्वा मनसा बहु दूरं गच्छति। कुत्र उपविष्टः अस्ति? स्वस्य आसन्दे उपविश्य मनसा कियत् दूरं गच्छति? यदा कल्पनां करोति, विचारं करोति, तदा यस्य स्थानस्य तस्य मनसि कल्पना अस्ति, कल्पनायां यत् स्थानमस्ति तस्मिन् स्थाने सः तिष्ठति। एवमेव स्वप्नावस्थायाम् अर्थात सुषुप्तिं यदा गच्छति, सुषुप्तिः संपूर्णतया नास्ति, इंद्रियाणि तस्य लयं प्राप्नुवन्ति, परं मनः तस्मिन् समये अपि लयं न प्राप्नोति। अतः मनः एव कियत् दूरं गच्छति पश्यामः चेत् तस्य इन्द्रियसहितं संपूर्णं तस्य यः देहः शरीरं तत्तु अत्रैव अस्ति शय्यायां। शय्यायां शयानः सन् तत्र निद्रायाम् अस्ति, शयानः अस्ति, तथापि कुत्र कुत्र अटनं करोति। कदाचित् हिमालयं गच्छति, कदाचित् तीर्थयात्रां करोति, कदाचित् मित्रसमीपं गच्छति, कदाचित् विदेशयात्रां करोति, बहुषु स्थानेषु भ्रमति। शयानः सर्वतः याति, सर्वत्र गच्छति। स्वप्नावस्थायां तस्य सर्वत्र गमनमस्ति। जागृत अवस्थायाम् एकत्र उपविष्टः अस्ति, उपविश्य कियत् सर्वं चिन्तनं करोति, विचारं करोति, सर्वत्र गच्छति। एवं अस्य आत्मनः विषये कथं चिन्तनं प्राप्यते? स्वरूपतया कथम्? अत्र कः भेदः दृश्यते? अयम् आत्मा मदामदः, अर्थात अपकर्ष उपकर्ष पूर्वकम् अस्ति, उत्साह अनुत्साह पूर्वकम् अस्ति। इत्युक्ते आत्मनि कश्चन भेदः दृश्यते। कदाचित् तिष्ठति, कदाचित् सर्वत्र अस्ति इति प्रतीयते, कदाचित् अत्र अस्ति, कदाचित् अन्यत्र अस्ति। कोऽपि यदि एवं वदति, भवान् अत्र अस्ति, भवान् सर्वत्र अस्ति, वयं कथं बोद्धुं शक्नुमः? परन्तु आत्मनः विषयं स्वीकृत्य चिन्तयामः चेत् सम्भवति, उपाधि द्वारा नास्ति। अतः आत्मनः तम् अर्थं बोधयितुमेव अत्र उच्यते एष मन्त्रः। तं मदामदं देवम्, अर्थात मदयुक्तम् अमदयुक्तम् एतं देवं मत् अन्यः कः ज्ञातुम् अर्हति, कः ज्ञातुं शक्नोति? भाष्यं पश्यामः। आसीनः अवस्थितः अचलः एव सन्, आसीनः अवस्थितः अचलः एव सन् दूरं व्रजति, दूरं व्रजति, शयानः याति सर्वतः, शयानः याति सर्वतः। एवम् असौ आत्मा देवः, एवं आत्मा देवः मदामदः, मदः समदः अमदश्च, समदः सहर्षः अहर्षश्च, विरुद्धधर्मवान्, विरुद्धधर्मवान्, अतः अशक्यत्वात् ज्ञातुम्, अतः अशक्यत्वात् ज्ञातुम् कः तं मदामदं देवं मदन्यः ज्ञातुमर्हति। आसीनः, आसीनः अर्थात अवस्थितः। प्रैक्टिकली वयं पश्यामः चेत् देहम् अधिकृत्य एव
अहम, त्वम, एषः, सः, कः, अपरः इत्यादि प्रयोगं कुर्मः। अयम, अहम, अयम, त्वम अथवा सः इत्यादि पद प्रयोगः देहमधिकृत्य क्रियते, केवलं देहमधिकृत्य न क्रियते, आत्मानमधिकृत्य अपि क्रियते। सदा सर्वदा यदा प्रयोगः भवति तदा तत्र एकः सामान्यांशः भवति, अपरः विशेषांशः भवति। सामान्यांशः विशेषांशः इति ज्ञातव्यं चेत् रज्जुसर्पः इति उदाहरणं स्वीकुर्मः। रज्जुसर्पः यदा उच्यते तदा अयं सर्पः इति भ्रान्तिः अस्ति। अयं सर्पः, अयं सर्पः यदा उच्यते तदा तत्र रज्जुदर्शनं नास्ति। रज्जुसर्पः तु अयं न सर्पः रज्जुः इति बोधानन्तरमेव रज्जुसर्पः इति कथनं सम्भवति। यावत् कालपर्यन्तं सर्पः इति अवबुध्यते, रज्जुः इति स्पष्टता नास्ति, रज्जुसर्पः इति वक्तुं न शक्यते। अतः अयं सर्पः इति वदामः। इदानीम् अयं सर्पः इति कथनानन्तरं केनचित् बोधितः अहं वास्तविकं स्वरूपं यदा अवगच्छामः तदा वास्तविकं स्वरूपं किमस्ति? अयं न सर्पः, इयं रज्जुः इति। अयं न सर्पः, इयं रज्जुः इति बोधः भवति। इदानीम् इयं रज्जुः, इयं रज्जुः इति इदमंशः, अयं सर्पः इति इदमंशः। सर्पस्य या प्रतीतिः अस्ति सा प्रतीतिः रज्जुः या अस्ति तस्याः गात्रानुरूपमेव सर्पस्य गात्रम्। रज्जुः या वर्तते तस्याः स्थूलता यावती सर्पस्यपि स्थूलता तावती। रज्जुः यावती दीर्घा वर्तते सर्पस्यपि दीर्घता तावती एव। एवं रज्ज्वायाः स्थाने सर्पदर्शनमस्ति। रज्जुं यदा अवगच्छामः तदा इयं रज्जुः इति वदामः। तस्मिन् स्थाने यदा सर्पं पश्यामः तदा अयं सर्पः इति वदामः। अयं इयं इति सामान्य ज्ञानमस्ति। कस्य? तस्य पदार्थस्य। इयं रज्जु इति रज्जुरूपेण यः पदार्थः तस्य सामान्य ज्ञानमस्ति। इयं विशेष ज्ञानमस्ति रज्जुः। इयं रज्जुः। तस्मिन्नेव स्थाने सर्पस्य प्रतीतिः भवति। तदा सामान्य ज्ञानं यदस्ति तत् सामान्य ज्ञानम् अनुवर्तते। तत् सामान्य ज्ञानम् अनुवर्तते इत्युक्ते तदा अयं सर्पः इति उच्यते। अयं च इयं च इति केवलं लिङ्गभेदः अस्ति। तात्पर्यं तु एकमेव अस्ति, पदमेकमेव अस्ति। लिङ्गभेदः कस्मात् आगतः अस्ति? सर्पः पुल्लिङ्गे इत्यस्मात्, अयं रज्जुः स्त्रीलिङ्गे इत्यस्मात्। इयं, परन्तु इयं वा अयं वा अदस्यैव खलु। अतः
शब्ददृष्ट्या एकमेव पदम् इत्युक्ते तस्मिन् परिवर्तनं नास्ति। अयं वदतु वा इयं वदतु वा अथवा नपुंसके इदं वा वदतु, अयम् इयम् इदं किमपि पदप्रयोगं कुर्मः, तद् एकमेव अस्ति। अतः तदेव अस्ति सामान्य ज्ञानम्, अर्थात तस्य सामान्यं। तस्मिन् विशेषं किमस्ति? तस्मिन् विशेषम् अस्ति सर्पज्ञानम् अथवा रज्जुज्ञानम्। अतः एकस्य पदार्थस्य सामान्यतया विशेषतया प्रतीतिः भवति। इदानीं सामान्यतया प्रतीतिः अहं, त्वं, भवान्, भवती, एषः, सः इत्यादि सर्वेषाम् एषा या प्रतीतिः अस्ति, तत्र सर्वेषां सामान्या एका प्रतीतिः का अस्ति? अहम् इति। यदि अहं नागलक्ष्मीं पृच्छामि भवती का इति, तदा नागलक्ष्मी भगिनी उत्तरं ददाति अहं नागलक्ष्मी। यदि अहं शंकरराव महोदयं पृच्छामि भवान् कः इति, अहं शंकररावः, अहम्। एकत्र स्त्रीलिंगे एकत्र पुल्लिंगे प्रयोगः अभवत्, अहं नागलक्ष्मी, अहं शंकररावः। तथापि अहम् इति उभयत्र समानमस्ति। जगति विद्यमानं सर्वमपि जनं स्वीकरोतु, सर्वः अपि एक पदप्रयोगं करोति अहम्। अस्ति उत नास्ति? अहम् इति पदप्रयोगः इति तस्य सामान्यमस्ति। तस्मिन् स्थाने यदा अन्यलिंगादि प्रयोगं करोति, देहम् अधिकृत्य करोति, अतः देहः तस्य विशेष ज्ञानमस्ति। अतः सामान्यं विशेषम् इति उभयत्र इति एतदुभयं सर्वत्र सर्वपदार्थेषु विद्यते। यथा अयम् इदम् अहम्, तथैव नपुंसके अपि स्वीकर्तुं शक्नुमः। सर्वपदार्थेषु अयमासन्दः, इदं गृहम्, इदं वनम्, इदं नगरम्, सर्वत्र सामान्य विशेष रूपेण प्रतीतिः अस्ति। एवं एव यदा सामान्य विशेषम् अधिकृत्य पश्यामः चेत् सामान्यं यदस्ति तत्, विशेषं यदस्ति तत्, द्वयोः मध्ये एषः यः भेदः अस्ति, तस्मात् एव वयम् एतत् अंतरं पश्यामः। आत्मनः दृष्ट्या यह आत्मा अर्थात यत् चैतन्यं ब्रह्म यदधिकृत्य मम देहं स्वीकृत्य अहमिति वदामि, तदेव चैतन्यं ब्रह्म भवति अपि विद्यमानमस्ति। तदधिकृत्य भवान् स्वस्य कृते भिन्न भिन्न रूपेण पदप्रयोगं करोति, अहं प्रसादः वा विवेको वा इत्यादि रीत्या। अन्ततो गत्वा सिद्धं किं भवति? अयम आत्मा यदस्ति ब्रह्म चैतन्यं तत्तु सर्वत्र व्याप्तमस्ति, परंतु देहम् अधिकृत्य अहं प्रयोगं करोमि, अहमत्र अस्मि। अतः अहमत्र अस्मि यदि मम उपाधिं स्वीकृत्य अहं जाग्रत व्यवहारं पश्यामः चेत् एकत्र विद्यमानः सन् अहं सर्वत्र मम चिंतन रीत्या चिंतनेन विचारेण मम प्राप्तिः अस्ति। तथैव स्वप्नावस्थायामपि एकत्र शयानः अहम् उपाधि दृष्ट्या अहमेव मन उपाधिं स्वीकृत्य इंद्रियादि उपाधयः ये आसन् ते इदानीम् अत्र सुप्ताः सन्ति, एतस्मिन् स्थाने सन्ति, परंतु मन उपाधिं स्वीकृत्य इत्युक्ते मनः आत्मानं विहाय कार्यं कर्तुं न शक्नोति। अतः मन उपाधि पूर्वकम् अयमेव आत्मा अन्यत्रपि विद्यमानं तत्र गच्छति आसीनः सन्नपि।
इदानीम् एकत्र तिष्ठति अन्यत्र गच्छति इति स्थिति गति द्वयमपि न कस्यापि संभवति। न कस्यापि संभवति इति विचारं करोति चेत् असंभवं संभवं कथं भवति? परमात्मा तो सर्वत्र अस्ति इत्येव बोद्धव्यम् इत्येव ज्ञातव्यमस्ति तस्य विद्यमानता। अतः उपाधिं पृथक् कृत्वा एव तदवगन्तुं शक्यते। एतस्मादेव उच्यते एते विषयः। कः विषयः? आसीनः अर्थात अवस्थितः अचलः एव सन् दूरं व्रजति। स्पष्टमेतत्। शयानः याति सर्वतः, शयानः एव सर्वतः याति गच्छति। एवं असौ आत्मा देवः कीदृशः? मदामदः समदश्च अमदश्च इति। समदः इत्युक्ते सहर्षः, अमदः इत्युक्ते अहर्षश्च। विरुद्ध धर्मः दृश्यते। अयम् आत्मा समदः एकस्मिन्नेव स्थाने एकस्मिन्नेव नगरे एकस्मिन् कोणे रोदनं प्रचलति। कश्चन मृतः दिवंगतः तत्र रोदनं प्रचलति। तस्मिन्नेव नगरे एकस्मिन् कोणे सर्वे नृत्यं कुर्वन्ति। एकः एव आत्मा, एकः एव आत्मा एकत्र रोदनं करोति, एकत्र नृत्यं करोति। विपरीतता वैपरीत्यं दृश्यते खलु। अतः अयम् आत्मा दर्शनेन कथं दृश्यते? समदः अमदः, कदाचित् हर्षपूर्वकः कदाचित् शोकपूर्वकः। एवं विरुद्ध धर्मवान् अयम् आत्मा दृश्यते। एवं यदि कश्चन पश्यति चेत् सः एतमात्मानं कदापि अवगन्तुं न शक्नोति। अतः अशक्यत्वात् ज्ञातुं, तस्मात् सः आत्मानम् अवगन्तुं न शक्नोति। एतस्मात् कारणात् अत्र अयं साधकः किं वदति? तं मदामदं देवं मदन्यः कः ज्ञातुम् अर्हति मां विहाय। अर्थात यः एतम् आत्मानम् एतद्रीत्या सुयोग्यतया अवगच्छति सः एव अवगन्तुं शक्नोति, जानाति। तद्विहाय इत्युक्ते शुद्ध बुद्धिं विहाय, सुसंस्कृत आत्मानं विहाय, सुसंस्कृत अंतःकरणं विहाय अन्यः अवबोद्धुं न शक्नोति इति। कस्मादेवम् अग्रे उच्यते। अस्मदादेः एव सूक्ष्म बुद्धेः पंडितस्य कस्यचित्। एव सूक्ष्मबुद्धेः पंडितस्य सुविज्ञेयः विज्ञेयः अयम् आत्मा, विज्ञेयः अयम् आत्मा इति गति नित्यानित्यादि विरुद्धानेक धर्मोपाधिकत्वात्। स्थिति गति विरुद्ध धर्मवत्वात् विरुद्ध विश्वरूप इव तामणिवत् अवभासते। अतः दुर्विज्ञेयत्वं दर्शयति। कस्तं मदन्यः ज्ञातुम् अर्हति इति। अस्मदादेः एव सूक्ष्म बुद्धेः पंडितस्य कस्यचित्। अर्थात कश्चित् अस्मादृशः। अस्मादृशः इत्युक्ते वयं विद्यमानाः 12-13 जनाः। इदानीं कति जनाः सन्ति कक्षायां? 12 छात्राः
मामपि स्वीकरोति चेत् त्रयोदश भवन्ति खलु। अस् अस्मादृशाः अस्मादृशाः इत्युक्ते एतावन्तः केचन, एवम् अन्यत्रपि केचन शृण्वन्ति, केचन सन्ति, ते अपि स्वीकरणीयाः। 12 जनानाम् एतदेकं ग्रुप् अस्ति, एवं बहवः सन्ति, केचन ग्रुप् मध्ये सन्ति, केचन ग्रुप्तः बहिः सन्ति, स्वयमेव एतादृशाः केचन इति। अर्थात् तादृशस्य कस्यचित् पंडितस्य, पंडितस्य इत्युक्ते पंडा नाम बुद्धिः अस्ति। बुद्धि इत्युक्ते पंडा, पंडा नाम बुद्धि, बुद्धि नाम विवेकवती बुद्धि, पंडा बुद्धि विवेकवती विवेचनवती बुद्धि अस्य अस्ति इति पंडा, सः एव पंडा इति उच्यते। अतः तादृशः पंडा सः एव बुद्धिमान् विवेकवान् किं भवति, पंडितः। कस्यचित् पंडितस्य, किमर्थं पंडितः इति उच्यते, सूक्ष्म बुद्धिः अस्ति इत्यस्मात्। अतः सूक्ष्म बुद्धेः पंडितस्य, अन्यथा पंडिताः तु बहवः सन्ति, स्वात्मानं पंडितं मन्याः अपि सन्ति, पंडिताः अपि सन्ति, परन्तु पंडितत्वेन स्थित्वा अपि सूक्ष्म बुद्धिरपेक्षिता अस्ति। किमर्थं, सूक्ष्मम् आत्मतत्त्वम् अवबोद्धुम् अवगन्तुम्। अतः सूक्ष्म बुद्धेः ते के सन्ति, वयं स्मः, अस्मदादयः। अतः अस्मदादेः तादृशस्य सूक्ष्मबुद्धेः पंडितस्यैव कस्यचित् अयम् आत्मा विज्ञेयः भवति। अन्यथा अयम् आत्मा विज्ञेयः न भवति। किमर्थं न भवति, यतः अत्र कथं दर्शनमस्ति, स्थितिगतिः दृश्यते। स्थितिगति, स्थितिश्च गतिश्च स्थितिगति, स्थितिगति अस्ति। अर्थात अयमात्मा तिष्ठति अथवा शयानः अस्ति, दूरमपि गच्छति। अयमात्मा अत्र अस्ति विद्यमानः। यथा कश्चन पक्षी उड्डयनं करोति, अथवा चिन्तयामः वयमपि फ्लैङ्ग् कुर्मः, कदाचित् एकस्मात् देशात् अन्यतरं देशं गच्छामः, अन्यत्र गच्छामः। यदा अन्यत्र गच्छामः तदा आत्मा अस्मत्तः पूर्वं तत्र विद्यमानः भवति। न भवति चेत् देहः मृतः भवति, मार्गे एव न गच्छति। अतः आत्मा अस्मत्तः पूर्वं गच्छति, तत्र विद्यमानः भवति। इत्युक्ते कथम् एवं सम्भवति, आत्मा तु तत्रापि अस्ति। यत्र अयं देहः तत्रापि अस्ति, अयं देहः यत्र यत्र गच्छति तत्रापि अस्ति, मनः यत्र अस्ति तत्रापि अस्ति। अनन्तरं मनः तावत् दूरं प्राप्नोति तदपि आत्मनः कारणात् एव। यथा विद्युत् तंत्री भवति, तंत्री इत्युक्ते विद्युतः प्रसारणाय तंत्रव्यवस्था, नेट्, अतः तदेव सर्किट इति उच्यते। सर्किट अस्ति चेत् तत् विद्युत् शीघ्रमेव तत्र सर्वत्र प्राप्नोति। इंटरनेट कृते तादृशं सर्किट न आवश्यकम्। विद्युत् निमित्तं तादृशं सर्किट अस्ति चेत् सर्वत्र प्राप्नोति। इंटरनेट कृते तादृशं सर्किट न आवश्यकम्। अस्ति, मर्यादा अस्ति, परन्तु इंटरनेट तथा व्याप्तं भवति। यदा व्याप्तं भवति, अस्माकं मोबाइल अत्र अस्ति, एतदेव मोबाइल वार्तालापं कुर्वन्तः गच्छन्तः भवामः चेत् किलोमीटर अनन्तरमपि तदेव लभ्यते खलु। अतः एतद् मोबाइल यदा तत्र गच्छति तर्हि मोबाइल मध्ये विद्यमानं नेट्, तत्र मोबाइल अस्ति तेन सह यात्रां करोति इति अस्ति वा, नास्ति। तद् नेट् सर्वत्र तथा लभ्यते, तस्मात् नास्ति चेत् न करोति, सामान्यम् अस्ति। एतस्य अंतःकरणस्य उपाधेः अपि सा एव स्थितिः अस्ति। अंतःकरणम् एतत् यत्र कुत्रापि गच्छति सर्वत्र परमात्मा अस्ति। एतस्मात् कारणात् अंतःकरणस्य तत्र गतिरस्ति।
अन्यथा अंतःकरणं तु स्वयं जडं न संभवति। तात्पर्यं किमस्ति? उपाधि दृष्ट्या यदा यदा पश्यामः तदा स्थितिगति विरोधः अस्ति। तिष्ठति अपि गच्छति अपि इति सर्वथा न संभवति। अहम उपविष्टः अपि अस्मि, अहम दूरमपि गच्छामि इति कथं संभवति? कश्चन वदति याने उपविश्य गच्छति खलु, विमाने उपविश्य गच्छति खलु, परन्तु विमानं तु गच्छति, यानं तु गच्छति। अतः स्थितिगति इत्युक्ते मम केवलम् आसने उपवेशन मात्रमेव स्थितिः नास्ति, यत्र उपविष्टः अस्मि तस्यापि स्थितिः। अतः स्थितिगति एतद्द्वयं कथमस्ति? विपरीतं। विपरीतम् अस्ति चेत् एकमेव इति कथं ग्रहीतुं शक्यते? तथैव नित्यानित्यादि स्थिति गति नित्यम् अनित्यम् आत्मा नित्यमिति उच्यते। वयं किं पश्यामः? मरणं भवति, जन्म भवति, गमनागमनमस्ति, एतत् सर्वं पश्यन्तः भवामः। अतः तत्रापि एवं बहवः अनेक विरुद्ध धर्माः सन्ति। तेषां विरुद्ध धर्माणाम् उपाधिः तदुपाधिद्वारा उपाधिकत्वात् अहमपि विरुद्ध धर्मवान्। देहः इति उपाधिः देहस्य देहांतर्गत धर्माः सन्ति जन्म मरणादिकम्। देह धर्मं स्वीकृत्य देहोपाधिं स्वीकृत्य अहम जन्म प्राप्नोमि, अहम मरणं प्राप्स्यामि इति मम बोधः अस्ति। तस्मात् अतः इंद्रियाणि स्वीकृत्य अहम बधिरः, अहम श्रोतुं शक्नोमि, अहम मंदबुद्धिः बुद्धिमधिकृत्य अथवा बुद्धिमान्। एवं इंद्रियादिकम् इंद्रियादि उपाधिं स्वीकृत्य तत्र तेषां धर्माणां कारणात् अर्थात् तत्तत् धर्मोपाधिकत्वात् कथं भवति? कीदृशं दृश्यते संपूर्णं जगत्? जगति अहं, मयि च जगत्, अथवा दृश्यं सर्वं कीदृशम् अस्ति? भगवान् शंकराचार्यः बहु उत्तमम् उदाहरणं ददाति। विश्वरूपः इव। विश्वरूपः इति एकः मणिविशेषपदार्थः अस्ति। यथा आदर्शः भवति काचः। काचः इति एकः विशेषपदार्थः भवति। तस्मिन् काचे, काचके, आदर्शे, दर्पणे वयं स्वस्य मुखं पश्यामः खलु? वयं स्वस्य मुखं पश्यामः। अत्र विश्वरूपमणिः काचसदृशः कश्चन यः मणिः अस्ति, तस्मिन् विश्वस्य घटनाः द्रष्टुं शक्नुमः। अतः बहुषु चलच्चित्रेषु तादृशं केचन ऐन्द्रजालिकाः दर्शयन्ति, मायाजालं रचयन्ति। एकं विशेषपदार्थं दर्पणं वा जलं वा किमपि तत्र अनन्तरं दर्शयन्ति, तत्र किं प्रचलति इत्यादि। एतत् सर्वम् उपायं कुतः गृहीतं? विश्वरूपमणितः एव। विश्वरूपमणेः एतदेव कार्यं। तस्मिन् विश्वस्य रूपाणि द्रष्टुं शक्नुमः। अतः विश्वरूपमणिरिति उच्यते। इत्युक्ते मणिरूप मणिनामना पदार्थविशेषः इति। विश्वरूपः इव अर्थात विश्वरूपदर्पणः इव। यथा दर्पणे भिन्नं भिन्नं सर्वं दृश्यते। अहं श्रुतवान् अस्मि केषुचित् स्थानेषु अमेरिकायामपि कुत्रचित् एवमस्ति, कश्चन दर्पणविशेषः अस्ति। तस्य पुरतः तिष्ठति चेत् स्वस्य स्वरूपं किञ्चित् भिन्नमेव दृश्यते। अतः दर्पणविशेषः इत्युक्ते पदार्थविशेषः। तथैव एषः कश्चन पदार्थः यत्र विश्वस्य भिन्नभिन्नरूपाणि द्रष्टुं शक्नोति। भवान्
स्वस्मिन्नेव भिन्न भिन्न रूपम् अपि द्रष्टुं शक्नोति। अथवा भगवान् किमुच्यते, चिन्तामणिवत् अवभासते। चिन्तामणिः, चिन्तामणिः इत्युक्ते यथा चिन्तयति, चिन्ता स्वयमेव मणिः अस्ति, यथा चिन्तयति तथा सर्वं प्रतीतिः। चिन्तामणिः चिंतन अनुगुणम, अर्थात भवतः पुरतः कश्चन तादृशः पदार्थः अस्ति यस्मिन् पदार्थे विश्वरूप मणौ, विश्वरूपे मणौ तत्र पुरतः स्थित्वा एवं वदति, इदानीं मां दर्शयतु। किं द्रष्टुम् इच्छते? अक्षयानन्दः हिमालये उपविश्य किं करोति? तदा सः मणिः अनुक्षणं भवन्तं तत्रैव हिमालयं नयति, हिमालये अत्र आश्रमम् आनयति, आश्रमस्य रूपं दर्शयति, तत्र विद्यमानम् अक्षयानन्दमपि दर्शयति। अतः यथा चिन्तयति तथा, यथा उच्यते कल्पवृक्षः इति। अतः जनाः वदन्ति, यदि कल्पवृक्षं भवान् पश्यति तर्हि तस्य अधः उपविश्य सिंहः इति चिन्तनं न करोति, न चेत् अनुक्षणं सिंहः तत्र प्रकटितः भविष्यति। अरे एषः मां खादिष्यति इति चिन्तनं भविष्यति चेत् भवन्तं खादिष्यति। यथा भवान् चिन्तयिष्यति तथा भविष्यति। अतः कल्पवृक्षस्य अधः उपविश्य यथा कल्पनां करोति सर्वं प्राप्यते, धनं वैभवं यत्किमपि। तथैव चिन्तामणिपदार्थस्य उपरि तस्य पुरतः उपविश्य यदि यत्किमपि चिन्तयति तत्सर्वं दर्शयति, चिन्तामणिवदवभासते। किम्? अयमात्मा कदाचित् अस्ति कदाचित् नास्ति, जन्म नास्ति तथापि जन्म प्राप्नोति, रोदनं करोति हास्यं करोति, रोदनं करोति रोदनं कारयति, हास्यं करोति हास्यं कारयति। एवं एतस्मिन् विश्वे एकः एव अद्वयः आत्मा, आत्मचैतन्यं किं किं रूपं दृश्यते? एवं पश्यति चेत् आत्मानं भिन्न भिन्न रूपेण पश्यति चेत् अवगन्तुं न शक्नोति। यदि अवगन्तुं न शक्नोति, अग्रे पठामः। अतः दुर्विज्ञेयत्वं दर्शयति, अतः दुर्विज्ञेयत्वं दर्शयति, कस्तं मदन्यः ज्ञातुमर्हति इति। कस्तं मदन्यः ज्ञातुमर्हति इति। ज्ञातुमर्हति इति। करणानामुपशमः शयनं, करणानामुपशमः शयनं, करणजनितस्य एकदेश विज्ञानस्य उपशमः, शयनस्य भवति। भवति। यदा च एवं केवल सामान्य विज्ञानत्वात्, यदा एवं केवलसामान्यविज्ञानत्वात् सर्वतः याति इव, सर्वतः यातीव, यदा विशेष विज्ञानस्तः यदा तदा स्वेन रूपेण स्थितः इव, तदा स्वेन एव सन् मन आदिगतिषु मनादिगतिषु तदुपाधिकत्वात् दूरं व्रजति इव, सः च इहैव वर्तते। तदुपाधिकत्वात् इव इव वर्तते। चिन्तामणिवदवभासते। अतः एतस्मात् कारणात्, किमर्थं? स्थितिगति नित्यानित्यादि विरुद्ध अनेक धर्मोपाधिकत्वात्, विरुद्ध धर्मवत्वात् विश्वरूपः इव चिन्तामणि इव अवभासते अयमात्मा। एतस्मात् कारणात्, अतः दुर्विज्ञेयत्वं दर्शयति। आचार्यः अथवा माता श्रुतिः अथवा आचार्यः यमराजः अत्र दुर्विज्ञेयत्वं दर्शयति। अर्थात् विज्ञेयत्वं नास्ति, सर्वथा न ज्ञायते इति नास्ति, परन्तु दुर्विज्ञेयः अस्ति, अर्थात् दुस्तरेण ज्ञेयः अस्ति। किमर्थं?
कारणम् अंतःशुद्धिः तन्निमित्तं प्रयासः एतत् सर्वम् आवश्यकं तदस्ति चेत् ज्ञानं संभवति विज्ञानं संभवति अन्यथा न संभवति अतः किं दर्शयति मदन्यः तं मदामदं देवं कः ज्ञातुमर्हति इति न कोऽपि कथं दृष्टान्तं दर्शयति करणानाम् उपशमः शयनम् शयनम् इत्युक्ते किम् करणानि करणानि इत्युक्ते कार्यकरणसङ्घातं देहेन्द्रियमनबुद्धि इत्यादीनि यदा इन्द्रियाणि उपशमं प्राप्नुवन्ति लयं प्राप्नुवन्ति स्वकारणं प्रति गच्छन्ति मनः स्वकारणं प्रति गच्छति बुद्धिरपि स्वकारणं प्रति गच्छति देहः किं करोति एवमेव तिष्ठति स्थूलदेहः यतः स्थूलदेहेन कुत्र गन्तव्यं अत्र पृथिव्याः कार्यमेव पृथिव्यामेव यत्रैव अस्ति यदा सूक्ष्मदेहः स्थूलदेहं त्यक्त्वा गच्छति तदा स्थूलदेहः मृद् भवति अन्यथा स्थूलदेहः एवमेव तिष्ठति परिणामतः किमस्ति करणजनितस्य अर्थात् करणानाम् उपशमः शयनम् अतः करणजनितस्य एकदेशविज्ञानस्य उपशमः भवति करणानां द्वारा जनितम् अर्थात् उत्पन्नं किम् उत्पन्नं विज्ञानं ज्ञानं किं तद एकदेशविज्ञानम् एकदेशविज्ञानम् इत्युक्ते उदाहरणं यथा बुद्धिः इति लयं यदा न प्राप्नोति तदा बुद्धेः विज्ञानं बुद्धेः विज्ञानम् इत्युक्ते अहमस्मि इति अयमहम् एषः अहम् अहं बुद्धिमान् अहं मूर्खो वा मंदबुद्धिः अहम् अहं करोमि अहं गच्छामि इति अहं अहं कर्तृत्वं सर्वं बुद्धिः अहम् अहम् इति कदा कर्तुं शक्नोति जाग्रत अवस्थायाम् अथवा स्वप्नावस्थायां जाग्रत अवस्थायां करोति चेत् इन्द्रियाणि सर्वाणि सर्वमपि अस्ति स्वप्नावस्थायां चेत् इन्द्रियाणि न सन्ति अतः एकदेशं तथैव इन्द्रियाणि यदा सन्ति तदा अहं शृणोमि इति श्रवणेन्द्रियम् अधिकृत्य श्रोतृत्वम् इति उच्यते अहं गच्छामि पादेन्द्रियं स्वीकृत्य गन्तृत्वम् इति उच्यते अतः मनुष्यः अहं पश्यामि भवन्तं पश्यामि अहं वदामि इत्यादि रूपेण एकैकम् इन्द्रियं मनः बुद्धिं च अधिकृत्य यत् विज्ञानं भवति तत् विज्ञानं किमस्ति तस्मिन् विषये वदति करणजनितम् अतः करणजनितस्य एकदेश विज्ञानस्य उपशमः शयानस्य भवति यदा सुप्तः भवति मनुष्यः तदा तस्य एकदेशजनितं सर्वमपि विज्ञानं तस्य तत्र भवति वा न उपशमः भवति तस्य विज्ञानस्य अपि उपशमः भवति तदानीमेव बुद्धि तत्र कार्यं दर्शयितुं शक्नोति यदा च एवं केवल सामान्य विज्ञानत्वात् सर्वतः याति यदा एवं स्थितिः अस्ति तदा केवलं सामान्य विज्ञानत्वात् एव सर्वतः याति इव तथा प्राप्यते यथा सर्वत्र गच्छति यदा विशेष विज्ञानस्थः तदा स्वेन रूपेण स्थितः इव अर्थात आत्मनः सामान्य ज्ञानं यदा अस्ति विशेष ज्ञानं यदा अस्ति सामान्यतः किम् अवगच्छति सामान्यतः अवगमनमत्र अहं मनुष्यः अहं स्त्री अहं पुरुषः अहं करोमि अहं गच्छामि अहं वदामि
अहम त्वम एषः सः इत्यादि सर्वोपाधिकम् उपाधिम् अधिकृत्य सर्वेषां विषये चिन्तनमिति सामान्यतः व्यवहारः अस्ति। अहम इति यदा चिन्तयति अहम मनुष्यः इति मनुष्यत्वं त्यक्त्वा मनुष्यः माया कार्यमस्ति, स्त्री पुरुषः माया कार्यमस्ति, मनुष्यः पशु इति माया कार्यमस्ति, योनयः सन्ति। एतत् सर्वं सम्यक् यदा विचिन्तयति विचारयति तदा तस्य विशेष विज्ञान स्थितिः भवति। विशेष विज्ञान स्थितौ अहम् अजः अव्ययः अमृतः इत्यादि रूपेण तस्य नित्य शुद्ध बुद्ध मुक्त स्वभावः सच्चिदानंद स्वरूपः इत्येव तस्य बोधः। तस्य एषः यः बोधः यदा अस्ति स्वेन रूपेण स्थितः भवति, अर्थात् सर्वाणि कार्याणि सन्ति अपि सः हस्तपादादीनां कार्यं प्रचलति चेदपि अहं न करोमि नैव किंचित् करोमि इति युक्तो मन्येत तत्त्ववित्, भगवद्गीतायाम् उक्तम्। अतः अहं तस्मिन् समये स्वेन रूपेण स्थितः इव सन् मन आदि गतिषु तदुपाधिकत्वात् दूरं व्रजति इव। मन आदयः सन्ति तेषां गतिः अस्ति, मनसः गतिः अस्ति, अतः मनोजवम् इति उच्यते। मनः स्वयं वेगवान् अस्ति, वेगवत् अस्ति, वेगेन गच्छति। तस्मात् हनुमान जी अपि मनसः वेगेन गच्छति, तदा मनोजवः इति उच्यते। अर्थात् मनसः तावान् वेगः एवं मनः इत्यादिषु वेगः अस्ति, तस्मात् तत् गतिम् अधिकृत्य तदुपाधिकत्वात् अर्थात् मन आदि उपाधि द्वारा एव अयम् आत्मा दूरं व्रजति, अथवा शयानः अस्ति, उपविष्टः अस्ति, गच्छन् अस्ति इत्यादि भिन्न भिन्न प्रयोगः भवति। अन्यथा अयम् आत्मा तु इहैव वर्तते, आत्मनि न किंचिदपि गत्यादि क्रिया वर्तते इत्यर्थः। एवं यः जानाति सः एव जानाति, अर्थात् तादृशाः वयमेव अवगन्तुं शक्नुमः, अन्यथा के अवगन्तुं शक्नुयुः इति तात्पर्यम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवाद स्वामी। धन्यवाद स्वामी जी। धन्यवादः स्वामीजी। धन्यवादः।